ಮುನಿತ್ರಯಂ ನಮಸ್ಕೃತ್ಯ ತದುಕ್ತಿಃ ಪರಿಭಾವ್ಯ ಚ ವೈಯಾಕರಣಸಿದ್ಧಾಂತ ಕೌಮುದೀಯಂ ವಿರಚ್ಯತೆ. ಇದಾನಿಂ ಪೂರ್ವಂ ಸಂಜಾತಂ ಇತಿ ಮನ್ಯೆ ಪ್ರತ್ಯಭಿವಾದೆ ಅಶೂದ್ರೆ ಇತಿ ಸೂತ್ರಸ್ಯ ವ್ಯಾಖ್ಯಾನಂ ಅಭವತ್. ಅಶೂದ್ರ ವಿಷಯೇ ಪ್ರತ್ಯಭಿವಾದೆ ಯದ್ವಾಕ್ಯಂ ತಸ್ಯ ಟೇಹೆ ಪ್ಲುತಃ ಸ್ಯಾತ್ ಸ ಚ ಉದಾತ್ತಃ ಇತಿ. ತಸ್ಯ ಉದಾಹರಣಂ ಭವತಿ ಅಭಿವಾದಯೇ ದೇವದತ್ತೋಹಂ ಆಯುಷ್ಮಾನ್ ಭವ ದೇವದತ್ತಾ ಇತಿ. ಪರಂತು ತತ್ರ ವಾಕ್ಯಸ್ಯ ಟೇಹೆ ಅರ್ಥಾತ್ ದೇವದತ್ತಾ ಇತ್ಯತ್ರ ತಕಾರೋತ್ತರ ಅಕಾರಸ್ಯ ಭವತಿ, ಸ್ತ್ರಿಯಾಂ ನ ಭವತಿ, ಸ್ತ್ರಿಯಾಂ ನ ಇತಿ ವಾರ್ತಿಕಸ್ಯ ಸತ್ವಾತ್. ಅಭಿವಾದಯೇ ಗಾರ್ಗ್ಯಹಂ ಆಯುಷ್ಮತಿ ಭವ ಗಾರ್ಗಿ ತಾವದೇವ, ಗಾರ್ಗಿ ಇತಿ ನಾಸ್ತಿ. एवं तत्र वाक्यस्य टेहे प्लुतः इष्यते इत्यत्र कः अभिप्रायः इत्युक्ते तस्य एवम् अभिप्रायः वर्तते. आयुष्मति तत्र नाम गोत्रं वा यत्र प्रत्यभिवादवाक्यान्ते प्रयुज्यते तत्रैव प्लुतः इष्यते इति. अर्थात् यत्र नाम भवति, देवदत्ता इति नाम वर्तते, अतः तस्य प्लुतः भवति. यदि केवलम् आयुष्मान् भव इति वदति तर्हि भव इत्यस्य तत्र न भवति, प्लुतः न भवति. एवमेव तद्वदेव एवं गोत्रं वा यदा भवति तत्र भवति. गोत्रस्य उच्चारणे तावत् इदानीं यस्य कस्यापि भारद्वाजगोत्रः वर्तते चेत् भारद्वाजा इति भवति. एवम् अनन्तरं वक्ति भो राजन्यविशां वेति वाच्यम् इति. भो भो शब्दस्य एवं क्षत्रियवाचकशब्दस्य अथवा वैश्यवाचकशब्दस्य यदि उच्चारणं कुर्मः तस्यापि एषः प्लुतः विकल्पतया भवति इति. तथा च तस्य उदाहरणं भवति आयुष्मान् येदि भोः, भो शब्दस्य भवति. आयुष्मान् येदि इन्द्रवर्मान्, अयं वर्म इति शब्दः क्षत्रियवाचकशब्दः, अतः वर्मान् इति भवति. तत्र यद्यपि वर्मन् इति शब्दः वर्तते तथापि तत्र प्लुतः तावत् अज्वर्णानाम् एव भवति इति कृत्वा नकारस्य तु प्लुतः नास्ति. कुतः? तत्र पूर्वमेव किमुक्तवन्तः, ह्रस्वदीर्घ प्लुतसंज्ञाः कस्य भवन्ति इत्युक्तवन्तः, अज्वर्णानामेव इति. अज्वर्णानामेव ह्रस्वदीर्घप्लुतसंज्ञाः भवन्ति इत्युक्तवन्तः. सत्यं खलु? अतः नकारस्य ह्रस्वः नास्ति, अतः तत्र वर्म इत्यत्र विद्यमान मकारोत्तर अकारस्य प्लुतः भवति, वर्मान् इति भवति. आयुष्मान् येदि इन्द्रपालिता इति. तत्र इन्द्रपालित शब्दस्य वैश्यवाचकशब्दात् तस्माद् उपरि अपि तस्योपरि अपि अयं प्लुतः भवति. तथा च एवं रूपं सिद्ध्यति इति. एवमेव अनन्तरं सूत्रं वर्तते दूराद्धूते च इति. दूराद्धूते च, दूरात् हूते च इति त्रिपदात्मकं सूत्रं वर्तते. त्रिपदात्मकं सूत्रम् अर्थात् अत्र दूरात् इत्यस्य अयम् अभिप्रायः. दूरात् यत्र प्रदेशे स्थितस्य प्रयत्न उच्चारितं शब्दं बोध्यमानपुरुषः न शृणोति तदा अधिकं प्रयत्नम् अपेक्षते चेत् तद्दूरम् इति कथ्यते. इदानीं भवान् कुत्र वर्तते? इदानीं वेदव्यासगुरुकुले अधः वर्तते. उपरि विद्यमानस्य यदि सम्बोधनं कर्तव्यं चेत् तर्हि कश्चन वर्तते, राजवर्धनतिवारी वर्तते, राजवर्धना इति वदति, सः न शृणोति. कुतः? भवतः प्रयत्नः अधिकः नास्ति. यदि उपरि विद्यमानस्य आह्वानं कर्तव्यं चेत् तर्हि अधिकप्रयत्नम् अपेक्षते. तथा च तद्दूरम् इति कथ्यते. यत्र प्रदेशे स्थितस्य प्रयत्नोच्चारितं शब्दं बोध्यमानपुरुषः न शृणोति किन्तु अधिकप्रयत्नं यदि भवति तदा शृणोति, तद्दूरम् इति कथ्यते. एवं हूतम् इति वर्तते. हूतम् इत्यस्य आह्वानम् इत्यर्थः. आह्वानम् इति. तथा च आह्वानम् अत्र सम्बोधनम् अपेक्षितम् इति, सम्बोधनं विवक्षितम्.
तथा पूर्वसूत्रात् वाक्यस्य टेः प्लुत उदात्तः इत्यादि अधिकारसूत्रं वर्तते अत्रापि वाक्यस्य टेः प्लुत उदात्तः इति। तथा च एवञ्च सूत्रार्थः इदानीम् एवं सम्पद्यते दूरात् सम्बोधने यद्वाक्यं तस्य टेः प्लुतः स्यात् इति। तस्य टेः प्लुतः स्यात् इति। तस्य उदाहरणं तावत् पूर्वम् उक्तवन्तः। किमिति? आगच्छ कृष्णा अत्र गौश्चरति इति। आगच्छ कृष्णा अत्र गौश्चरति इति। तथा च आगच्छ कृष्णा अत्र गौश्चरति इति तत्र किं भवति? कृष्णा इत्यस्य प्लुतः भवति इति। प्लुते सति प्लुतः प्रगृह्य अचिनित्यम् इति सूत्रेण तत्र किं भवति? सन्धिः न भवति, प्रकृतिभावः भवति इत्यभिप्रायः। एवमेव अनन्तरं सूत्रम् अनन्तरम् अपरमपि उदाहरणं दीयते अनेन। अपरमपि उदाहरणं वर्तते। कः? सक्तून् पिब देवदत्ता इति। सक्तून् पिब दत्ता। न केवलं दूरात् सम्बोधने एव अयं प्लुतः भवति, अपि तु समीपस्थस्य सम्बोधने अपि भवति इति ज्ञापयितुं समीपस्थस्यापि केवलसम्बोधनपरत्वे भवति इति। सम्बोधनपरत्वे वा अथवा तदन्यत्रापि भवति इति उदाहरणार्थं सक्तून् पिब देवदत्ता इति। देवदत्ता इति तत्र दूरे नास्ति सः देवदत्तः, समीपे विद्यमानत्वेपि तत्रापि भवति इति तत्र बोधनार्थं इदम् उदाहरणं दत्तं वर्तते। सक्तून् पिब। सक्तून् इत्युक्ते किं स्वीट् किं मधु पिब इति वदति तत्र। मधु पिब इति। एवम् अनन्तरं सूत्रं हैहे प्रयोगे हैहयोः इति। हैहे प्रयोगे है हे इति अव्यये संबोधनद्योतके अव्यये एते संबोधनद्योतके अव्यये। तथा च तयोः प्रयोगे हैहयोः प्लुतः भवति इति अभिप्रायः। हैहयोः एतयोः प्रयोगे दूरात् हूते दूरात् दूते च इति अनुवर्तते। यद्वाक्यं तत्र हैहयोः एव प्लुतः भवति इत्यभिप्रायः। तस्य उदाहरणं भवति है राम। रामं प्रति वक्ति है राम इति। एवं हे राम, राम हे कुत्रापि प्रथमं वा प्रयोगं करोतु हे इति, अनन्तरं वा प्रयोगं करोतु, तत्र सर्वत्रापि रामशब्दस्य न भवति प्लुतः, अपि तु हे इति शब्दस्यैव भवति इत्यभिप्रायः। भोः अत्र किमर्थम् इदं सूत्रं व्यर्थं खलु इति। कुतः इत्युक्ते उत्तरत्र सूत्रं वर्तते। उत्तरत्र गुरोरनृतो अनन्त्यस्याप्येकैकस्य प्राचाम् इति सूत्रं वर्तते। अग्रे सूत्रम् अग्रिमसूत्रं तत्र किं वक्ति? सर्वेषामपि प्लुतः भवति इति तत्रापि वक्ति। हे इत्यस्यापि भवति, है इत्यस्यापि भवति इति। तथा च अनेनैव सूत्रेण अनेनैव गुरोरनृतो अनन्त्यस्यापि एकैकस्य प्राचाम् इति सूत्रेणैव है हे इति शब्दयोः प्लुतः प्लुते सिद्धे किमर्थम् इदं सूत्रं व्यर्थं खलु इति चेत् भोः न व्यर्थं। व्यर्थं सत् कञ्चिदर्थं ज्ञापयति। अर्थात् गुरोरनृतो इत्यनेनैव सूत्रेण सिद्धं वर्तते है एवं हे इत्यस्यापि प्लुतः। अथापि इदं सूत्रम् आरब्धम् इति कृत्वा सिद्धे सति आरभ्यमानः विधिः नियमाय कल्प्यते। तथा च कः नियमः इत्युक्ते है हे इति शब्दयोः प्रयोगे न अन्यस्य कस्यापि न भवति प्लुतः, अपि तु है हे इति शब्दयोः एव भवति इति ज्ञापनार्थम् इदं सूत्रं। तथा च इदानीं परन्तु गुरोरनृतो इति सूत्रे तु सर्वेषामपि भवति इति तत्र वक्ति। अतः अनेन सूत्रेण है हे अनयोः एव भवति प्लुतः इति ज्ञापयितुम् एव इदं सूत्रम् आरब्धम् इति।
अनन्तरं सूत्रं वर्तते गुरोरनृतो अनन्त्यस्याप्यैकैकस्य प्राचाम् इति। गुरोरनृतो अत्रापि दूराद्धूते च इत्यनुवर्तते। तथा च वाक्यस्य टेः प्लुत उदात्तः इति सूत्रस्यापि अधिकारसूत्रस्यापि अत्र प्रवृत्तिः वर्तते। तथा च एवं सूत्रार्थः सम्पद्यते। इदानीं दूरात् धूते यद्वाक्यं तस्य रुद्भिन्नस्य अनन्त्यस्यापि गुरोः वा प्लुतः स्यात् इति। अर्थात् रुद्भिन्न गुरोः अनृतः इत्युक्तवन्तः। तत्र अनृतः न ऋतः अनृतः इति। न ऋतः अर्थात् ऋकारभिन्नस्य इत्यभिप्रायः। तथा च दूरात् सम्बोधने यद्वाक्यं तत्र सम्बोध्यमानवाचकं यत् पदं भवति तदवयवस्य ऋकारभिन्नस्य अनन्त्यस्यापि गुरोः अर्थात् गुरोः एव भवति। गुरोः प्लुतः भवति, न तु लघोः। लघोः प्लुतः न भवति, गुरोः एव। गुरु नाम संयोगे गुरु इत्युक्तवन्तः पूर्वमेव, दीर्घं गुरु इति। तथा च दीर्घस्यैव भवति इति उक्तवन्तः। तथा च किं भवति इदानीं पश्यतु। तत्र उदाहरणं वक्ति। देवदत्ता इत्यस्ति। देवदत्ता इत्यत्र दे इत्यत्र एकारः यद्यपि गुरुः वर्तते, गुरुवर्णः वर्तते, ऋकार भिन्नः वर्तते। देवदत्ता इति सम्बोधनं, दूरात् सम्बोधने यद्वाक्यं तस्य ऋद्भिन्नस्य अनन्त्यस्य, अनन्त्यस्य नाम अन्त्ये अविद्यमानस्यापि भवति इति। तथा च अन्त्ये अविद्यमानस्यापि तत्र प्लुतः भवति इत्युक्तत्वात् दे इत्यत्र एकारस्य भवति। तथा च देवदत्ता इति वक्तव्यम्। एवमेव दत्ता इत्यत्र तकारः संयुक्तः वर्णः वर्तते। संयुक्तवर्णे परे पूर्ववर्णः गुरु भवति, संयोगे गुरु इत्युक्तत्वात्। तथा च दकारस्यापि यदि प्लुतः भवति चेत् देवदत्त इति वक्तव्यम्। अनन्तरं पूर्वसूत्रेणैव दूराद्धूते च इति सूत्रेण तु तत्र उक्तमेव वर्तते, अन्त्यस्यापि प्लुतः भवति इति देवदत्ता इति भवति। अत्र दलकृत्यं चिन्त्यते। गुरोः किम् इति। गुरोः किं, गुरुवर्णस्यैव किमर्थम् अयम् इत्युक्ते तत्र देवदत्ता इत्यत्र विद्यमान वकारस्य न कर्तव्यम् इत्यभिप्रायः। अन्यथा किं स्यात्, देवदत्ता इत्यत्र वकारोत्तर अकारस्यापि किं स्यात्, अयं प्लुतः स्यात्। प्लुतः अनन्त्यस्यापि इत्युक्तत्वात् वकारस्यापि स्यात्। वकारस्य मा भूत् इत्येतदर्थं तत्र गुरोः इति। वकारोत्तर अकारः न गुरुवर्णः, अतः तस्य न भवति इत्यभिप्रायः। अनृतः किम् इति। रुद्भिन्नस्य इति किमर्थम् उक्तवन्तः। रुद्भिन्नस्य इति किमर्थम् इति चेत् कृष्ण, कृष्ण इत्यत्र ककारोत्तर ऋकारः यद्यपि गुरुवर्णः एव संयोगे परत्वात् तथापि तस्य न प्लुतः न इष्यते अस्माभिः। अतः नो चेत् अत्रापि कृष्ण इति तत्रापि प्लुतः स्यात्, परन्तु तत्र कृ इत्यत्र ऋकारस्य न भवति रुद्भिन्नस्य इत्युक्तत्वात्। केवलं नकारोत्तर अकारस्य भवति दूराद्धूते च इति। एवम् अत्र गुरोरनृतो अनन्त्यस्यापि एकैकस्य, गुरोः अनृतः अनन्त्यस्य अपि एकैकस्य प्राचाम् इति षट्पदात्मकं सूत्रं वर्तते। अत्र एकैकस्य इति तद्वाक्यस्य किं प्रयोजनम् इत्युक्ते एकैकग्रहणेन पर्यायार्थम्, अर्थात् अत्र देवदत्ता इत्यत्र दकारोत्तर एकारस्य यदि प्लुतः भवति तर्हि दत्ता इत्यत्र विद्यमान दकारोत्तर अकारस्य न भवति। दकारोत्तर अकारस्य भवति चेत् दकारोत्तर एकारस्य न भवति। एकैकग्रहणं पर्यायार्थम्, अर्थात् एकस्य यदि भवति अन्यस्यापि न भवति, तदा अन्यस्य न भवति इति ज्ञापयितुम् एवं कृतवन्तः इत्यभिप्रायः। एवं एकैकग्रहणं पर्यायार्थम् इति वक्ति। इह प्राचाम् इति योगो विभज्यते, तेन सर्वः प्लुतः विकल्प्यते। अत्र प्राचाम् इति योगः, अर्थात् गुरोरनृतो अनन्त्यस्याप्यैकैकस्य इति एकं सूत्रं,
प्राचाम् इति अपरं सूत्रं योगः विभज्यते नाम योगः नाम सूत्रम् इत्यर्थः तस्य सूत्रस्य विभागः क्रियते तथा च प्राचां मते भवति नवीनमते न भवति इति तथा च सर्वत्रापि विकल्पः सर्वत्रापि प्लुतः विकल्प एव इति ते वदन्ति इत्यभिप्रायः अनन्तरं सूत्रम् अप्लुतवदुपस्थिते इत्यस्ति तस्य सूत्रस्य व्याख्यानं श्वः अथवा रात्रौ कुर्मः एवं भवतु अद्य अलम् नासाय भो नासाय शेषाय गुणराशय यस्याय शुद्धविद्यामत्वाय नमो नमः तपस्वाध्याय शुश्रूषा कृष्णं विशाखं विश्वेश्वरं परिव्राशिकवर्तिनम् हरे